जय हो शनिदेव महाराज की। स्वागत है पंडित अनुकूल मिश्रा शास्त्री वीडियो में। भक्तों, आज आपको शनिदेव चुने हैं। आज आपका भाग्यशाली उदय होने वाला है। आज अगर आप वीडियो में आए हैं तो शनिदेव की आप पर कृपा बरसने वाली है। कल एक व्यक्ति ने इस मंत्र को आधा अधूरा छोड़कर सुना होगा, उसके बाद उसके घर में पता नहीं अचूक शक्ति भटकने लगी। इतना अपार धन उसके घर में आने लगा कि हम आपको बता नहीं सकते हैं। उसके अकाउंट में रातों रात करोड़ों पति ने कोई प्राप्त कर दिया। यह शनिदेव की कृपा है, यह आप जान सकते हैं। आज इस मंत्र को अनदेखा मत करना, वरना शनिदेव नाराज हो जाएंगे। आज इस मंत्र को पूरा लास्ट तक सुनकर जाइएगा, आपकी सारी संकट को हल लेंगे शनिदेव जी। जब कोई संकट साथ ना दे, जब धन की बहुत कमी हो जाए, तब इस मंत्र को 2 मिनट मात्र सुन लीजिएगा। आपकी सारी मनोकामना पूर्ण करने वाले शनिदेव जी हैं। किसी के राशि में भी शनिदेव परेशान नहीं करेंगे। इस मंत्र से शनिदेव को शांति प्रदान होता है और शनिदेव कृपा करते हैं। आइए भक्तों, मंत्र का श्रवण करते हैं। ओम प्रां प्रीं प्रों सः शनिश्चराय नमः। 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 ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों शनिश्चराय नमः। ओम प्रां प्रीं प्रों सः शनिश्चराय नमः। ओम प्रां प्रीं प्रों सः शनिश्चराय नमः। ॐ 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 प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ ॐ प्रां प्रीं प्रों सः शनिश्चराय नमः। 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 ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः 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 शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः शनिश्चराय नमः। ॐ प्रां प्रीं प्रों सः शनिश्चराय नमः। जय हो शनिदेव महाराज की। भक्तों वीडियो को लाइक कमेंट शेयर अवश्य करिएगा। हर हर महादेव।